स्वस्ति संकल्पिता पुण्याः वाचन आराधन कर्मणि वृद्धिं भवन्तो ब्रुवन्तो ॐ रुद्ध्यास्म हव्येन तमसोपसद्य देवं मित्रधेयं नो अस्तु अनुराधान् हविषा बद्धयन्तः ॐ तच्छय्यो आवृणीमहे धारण्यज्ञमदये स्वस्तिरस्तुनः निर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं तन्नो अस्तु द्विपदे चण्डदस्पदे ॐ शान्तिः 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 ॐ सहना वदतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 साहस्ताद्दर्भान् गृहीत्वादान् करगोपरि विन्यस्य साक्षरमध्यमात्रं करगवामपार्श्वे विन्यस्य अथ करगदलम् अर्घ्यजले सिञ्चन् ॐ सपरिवाराय श्रीमते सुदर्शनाय नमः।